गणेशपुराणं क्रीडाखण्ड एकसप्ततितमोऽध्यायः। विनायकस्याश्रमे गमनम्। कवाच अपरस्मिन् दिने ब्राह्मन् राजा भद्रासनं गतः। अमात्यान् वीरमुख्यांश्च वृद्धांश्च सुहृदो द्विजान् आकार्य च नमस्कृत्य जगाद हदि संस्थितम्। राजोवाच विवाहाय तो पुत्रस्य समाहूतो विनायकः। उत्पाता बहवो जातास्ते च तेन निराकृताः। अदित्यै च मया प्रोक्तं शीघ्रं ते तनयं शुभम् आनयिष्ये। तत्र बहो दिवसा जग्मुरजसा स्वस्तेषु त्रिषु लोकेषु विवाहोऽस्य विचिन्त्यताम्। अमात्यावोचुः सम्यग्वक्तं महाराज विलम्बो विघ्नकारितः। जातो विवाहकार्येऽस्मिन् गतेऽस्मिन् स विधीयताम्। विनायकप्रसादेन सर्वमव्याकुलं जगत्। दूरस्थानां च सुहृदां प्रेष्यन्तलग्नपत्रिकः। दूतांश्च सर्वसंभारान् कर्तुं ग्रामेषु युज्यत। कवच इति प्रकृतिवाक्यानि श्रुत्वा लोकसभासदः। साधुक्तमिति तत्रोचस्ततो राजा जहर्ष च। ज्योतिर्वेद्भिर्लग्नदिनं निश्चिकाय तदैव सः। प्रेषयामास सुहृदो दूतानाकारितुं शुभान्। सामग्रीं कारयामास दूतैराप्तैर्यथाविधि। ततो मगधराजोऽपि सुतामादाय तां पुरीम्। आययो सर्वसुहृदो नानादिग्भ्यः समागताः। उपायमानि भूरिणि दधुस्तेऽन्योन्यमादरात्। देवतास्थापनं तौ च चक्रतो सुमहोत्सवान्। साङ्गोपाङ्गविवाहं तौ सम्यक् सम्पाद्य यत्नतः। तोषयामास तुर्विप्रान् सर्वलोकान् धनादिभिः। विसृज्य सुहृदः सर्वांस्ततो राजा विनायकम् भूषयामास विविधैर्भूषणैरंशुकैर्वरैः। अभ्यज्य भोजयामास स्वाद्वन्नं सह बन्धुभिः। ततो रथं समारुह्य सह तेन नृसत्तमः। ययोवादित्रनिर्घोषैः कश्यपाश्रममुत्तमम्। ततो नागरिका सर्वे हित्वा कृत्यानि निर्ययुः। भोजनं पठनं निद्रा व्यासङ्गतत्यजुस्तदा।
अकृत्वा स्वस्ववेषं ते त्वरया निर्ययुः पुरात् तत बालसहस्राणि रुरुधुस्तं विनायकम् अस्मांस्त्यक्त्वा कथं यासि कथं निष्ठुरतां गतः गमिष्य इति पूर्वं नः कथं नोक्तं प्रसङ्गतः अभुक्त्वास्मद्गृहे यासि कथं तं निजमाश्रमम् कश्चित् बालो दधारास्य पादपद्मं रुदन्मुहुः कश्चित् स्नेहात् समालिङ्ग्य दधार करपङ्कजम् पौराङ्गनास्तथैवैनं बालामुग्धा स यौवनाः विपर्यस्य निजाभूषा अययुस्तं विलोकितुम् यथा पाथो निधिं सर्वां वर्षाकाले समुद्रगाः यान्ति हंस यथा मुक्ता समोहं मरुतो हरिम् अतिप्रीतियुता प्रोचुः कथं यासि विनायक अकस्मात् स्नेहमुत्सृज्य कथं निष्ठुरतां गतः कवच रथाधवत तारासो दृष्ट्वा तान् नृपसंयुतः परिश्रान्तान् धावमानान् स्खलत्पततोऽपि च तानुवाच ततः सर्वान् मुहूर्तं त्वरया जनाः नृपेण सहित शीघ्रम् आगतो नगरात् बहिः इदानीं प्रार्थये सर्वान् न त्याज्या करुणामयी अपराधास्तु क्षन्तव्या मया वसदने कृताः न च त्याज्य परिचयो यदि वो दर्शनं भवेत् एवं तद्वाक्यमाकर्ण्य पौरा सर्वेषु चान्विताः रोमाञ्चाञ्चित्तमात्रास्ते प्रोच्चोर्गदगदया गिरा जनावुचुः न माया मायिनस्तेऽस्ति सर्वस्य जगतः पितुः न पिता त्यजते बालान् सापराधानपि ध्रुवम् न चन्द्र उष्णतां याति सुवर्णनीलतामपि कथं निष्ठुरतां यातः कथं गन्तुं समुत्सुकः पूर्वमेव न चागाश्चेत् तदा शोको न सम्भवेत् चोरयित्वा कथं यासि सर्वेषां नो मनांसि च कथं कार्यं करिष्यामो नीतेषु नो मनस्सु च जले नष्टे जलचराः कथं जीवन्ति तद्वद प्राणे गते शरीरेण किं प्रयोजनमस्ति नः कस्तत्र प्रतिकारः स्यात् इक्षुश्चेत् स्रवते विषम् तस्मान्नोणय यत्र त्वं यासि तत्र स्वकिङ्करान् तद्वच परिकर्ण्यासो प्रोचे गदया गिरा मुञ्चन् नेत्राश्रुबहुलं सर्वान् स्त्रीवृद्धबालकान् देव उवाच न खेद सर्वदा कार्यो न वियोगो मम क्वचित्
सर्वान्तर्यामिनोपाय हीनस्यानन्दरूपिणः न चित्तस्य समाधानं भवेद्वै चिन्तनेन मे मम मूर्तिमृदा कृत्वा पूजयन्तो गृहे गृहे सङ्कटं वो यदा तु स्यात् स्मर्तव्योऽहं तदा जनाः साक्षात्कारं प्रदास्यामि नाशयिष्यामि सङ्कटम् कवच वचनं तत्समाकर्ण्य ननन्दो सर्वनागराः नेमुप्रदक्षिणीकृत्य जयशब्दै प्रतुष्टुवुः गृहीत्वाज्ञां ययुः सर्वे पौरा स्वं स्वं निवेशनम् विनायकोऽपि शीघ्रं स रथारूढो ययो पुरः काशीराजेन सहितो मातृदर्शनलालसः स ददर्श परावृत्यं मुक्तं पौरकुमारकान् आक्रन्दतस्तानुवाच पुनर्यास्येव जन्तु हि चिन्ता न कार्या सत्यं वो ब्रवीमि नानृतं क्वचित् एवं तान् स परावृत्य क्षणात् स्वाश्रममाप्तवान् इति श्रीगणेशपुराणे क्रीडाखण्डे विनायकाश्रमं प्रतिगमनं नामैकसप्ततितमोऽध्यायः।